ఇలా ప్రార్థించిన దేవతల శరణాగతిని మానసికంగా దర్శనం చేశారా మనందరికీ తేలిక మాటల్లో అందించే ప్రయత్నం చేశారా అన్నట్టుగా ఒక అన్నమాచరుల కీర్తన గుర్తొచ్చింది మాధవ మధుసూదనా माधवा केशवा मधुसूदन विष्णु विष्णुश्रीधरा पदनखं चिन्तयामि योऽयम् माधवा केशवा मधुसूदन विष्णु विष्णुश्रीधरा पदनखं चिन्तयामि योऽयं वामनगोविन्द वासुदेव प्रद्युम्न राम राम रामकृष्ण नारायणाच्युत वामन गोविन्द प्रद्युम्न राम राम कृष्ण रामकृष्ण नारायणाच्युता पुण्डरीकाक्ष दैवपुण्डरीकाक्ष दामोदरानिरुद्ध नैव पुण्डरीकाक्ष नामत्र याधीश नमो नमो नाम त्र नमो नमो माधवा केशव मधुसूदना विष्णुश्रीधरा पदनखं चिन्तयामि योऽयम् पुरुषोत्तमा पुण्डरी काक्षदिव्या हरिसङ्कर्षणा अधोक्षजा पुरुषोत्तमा पुण्डरी काक्षदिव्या हरिसङ्कर्षणा अधोक्षजा नरसिंहर्षिकेश न നരസിംഹ ഋഷി കേസ നഗരാത്രി വിക്രമ നരസിംഹ ഋഷി കേസ നഗരാത്രി വിക്രമ ശരണാഗത രക്ഷാ ജയ ജയ സെവീ ശരണാഗത രക്ഷാ ജയ ജയ സെവീ माधवा केशवा मधुसूदना विष्णुश्रीधरापदनखं चिन्तयामि योऽयम् महिता जनादन मच कूर्मवरा सहज भार्गव बुद्ध कल्की महिता जनादना मष कूर्मवरा सहज भार्गव बुद्ध जय कल्की विहिता विज्ञान विज्ञानश्रीवेङ्कटेशुभकरं विहिता विज्ञान श्रीवेङ्कटेशुभकरम् अहमिह तव पददास्यम् अनिसं भजामि अहमिह तव पददास्यम् अनिसं भजामि माधवा केशव मधुसूदना विष्णुश्रीधरापदनखं चिन्तयामि यूयम् चिन्तयामि यूयम् ఇలా దేవతలంతా మొరపెడుతూ ఉంటే మందహాసంతో చూస్తున్న స్వామి ఆ తర్వాత ఏమన్నారు ఏం చేయబోతున్నారు అనేది మరలా కలుసుకొని తెలుసుకుందాం అంతవరకు స్వస్తి నమస్కారం